अथ सांख्ययोगः। अथ सांख्ययोगः। अथ सांख्ययोगः। संजय उवाच संजय उवाच। संजय उवाच। तं तथा कृपयाविष्टम् तं तथा कृपयाविष्टम्। तं तथा कृपयाविष्टम्। अश्रुपूर्णाकुलेक्षणम् अश्रुपूर्णाकुलेक्षणम्। अश्रुपूर्णाकुलेक्षणम्। विषीदन्तमिदं वाक्यम् विषीदन्तमिदं वाक्यम्। विषीदन्तमिदं वाक्यम्। उवाच मधुसूदनः। उवाच मधुसूदनः। उवाच मधुसूदनः। श्रीभगवानुवाच श्रीभगवानुवाच। श्रीभगवानुवाच। कुतस्त्वाकश्मलमिदम् कुतस्त्वाकश्मलमिदम्। कुतस्त्वाकश्मलमिदम्। विषमे समुपस्थितम्। विषमे समुपस्थितम्। विषमे समुपस्थितम्। अनार्यजुष्टमस्वर्ग्यम् अनार्यजुष्टमस्वर्ग्यम्। अनार्यजुष्टमस्वर्ग्यम्। अकीर्तिकरमर्जुन अकीर्तिकरमर्जुन। अकीर्तिकरमर्जुन। क्लैब्यं मास्मगमः पार्थ। क्लैब्यं मास्मगमः पार्थ। क्लैब्यं मास्मगमः पार्थ। नैतत्त्वय्युपपद्यते नैतत्त्वय्युपपद्यते। नैतत्त्वय्युपपद्यते। क्षुद्रं हृदय दौर्बल्यम् क्षुद्रं हृदय दौर्बल्यम्। क्षुद्रं हृदय दौर्बल्यम्। त्यक्त्वोत्तिष्ठ परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच अर्जुन उवाच। अर्जुन उवाच। कथं भीष्ममहं सङ्ख्ये कथं भीष्ममहं सङ्ख्ये। कथं भीष्ममहं सङ्ख्ये। द्रोणं च मधुसूदन द्रोणं च मधुसूदन। द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि इषुभिः प्रतियोत्स्यामि। इषुभिः प्रतियोत्स्यामि। पूजार्हावरिसूदन पूजार्हावरिसूदन। पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान्। गुरून् हत्वा हि महानुभावान्। गुरून् हत्वा हि महानुभावान्। श्रेयो भोक्तुं भैक्ष्यमपीह लोके श्रेयो भोक्तुं भैक्ष्यमपीह लोके। श्रेयो भोक्तुं भैक्ष्यमपीह लोके। हत्वार्थकामांस्तु गुरूनिहैव हत्वार्थकामांस्तु गुरूनिहैव। हत्वार्थकामांस्तु गुरूनिहैव। भुञ्जीय भोगान् रुधिरप्रदिग्धान् भुञ्जीय भोगान् रुधिरप्रदिग्धान्। भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयः न चैतद्विद्मः कतरन्नो गरीयः। न चैतद्विद्मः कतरन्नो गरीयः। यद्वा जयेम यदि वा नो जयेयुः यद्वा जयेम यदि वा नो जयेयुः। यद्वा जयेम यदि वा नो जयेयुः।
यानेव हत्वा न जिजीविषामः यानेव हत्वा न जिजीविषामः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः तेव स्थिताः प्रमुखे धार्तराष्ट्राः तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः कार्पण्यदोषोपहतः स्वभावः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः पृच्छामि त्वां धर्मसम्मूढचेताः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् न हि प्रपश्यामि ममापनुद्यात् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् यच्छोकमुच्छोषणमिन्द्रियाणाम् यच्छोषमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् अवाप्य वसपत्नमृद्धम् अवाप्य वसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् राज्यं सुराणामपि चाधिपत्यम् राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच एवमुक्त्वा हृषीकेशम् एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप गुडाकेशः परन्तप तपः वा तपवाजि பரந்தபதா அம்மா சில புத்தகங்கள்ல பரந்தபான்னு போட்டிருக்கும் பரந்தபதா ओके गुडाकेशः परन्तप गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः तमुवाच हृषीकेशः तमुवाच हृषीकेशः प्रहसन्निव भारत प्रहसन्निव भारत प्रहसन्निव भारत सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः विषीदन्तमिदं वचः विषीदन्तमिदं वचः श्रीभगवानुवाच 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 अशोच्यानन्वशोचस्त्वम् अशोच्यानन्वशोचस्त्वम् अशोच्यानन्वशोचत्वम् प्रज्ञावादांश्च भाषसे प्रज्ञावादांश्च भाषते प्रज्ञावादांश्च भाषते
गतासून गतासूंश्च गतासून गतासूंश्च गतासून गतासूंश्च नानुशोचन्ति पण्डिताः नानुशोचन्ति पण्डिताः नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासम् न त्वेवाहं जातुनासं न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न त्वं नेमे जनाधिपाः न त्वं नेमे न जनाधिपाः न चैव न भविष्यामः न चैव न भविष्यामः न चैव न भविष्यामः सर्वे वयमतः परम् सर्वे वयमतः परम् सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा कौमारं यौवनं जरा कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः तथा देहान्तरप्राप्तिः तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः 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 आगमापायिनो नित्याः आगमापायिनो नित्याः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत यं हि न व्यथयन्ति एते यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते நான் திருப்பி ஒரு தடவை சொல்றேம்மா यं हि न व्यथयन्ति एते यं हि न व्यथयन् इत्येते अजि ஆமா கரெக்ட் व्यथयन्ति एते व्यथयन्ति एते यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ समदुःखसुखं धीरम् समदुःखसुखं धीरं समदुःखसुखं धीरम् सोऽमृतत्वाय कल्पते सोऽमृतत्वाय कल्पते सोऽमृतत्वाय कल्पते